नमो नमः। सर्वेषां सुप्रभातम्। अद्य वयं माननीयः प्रधानमन्त्री श्री नरेंद्र मोदी महोदयः एकं सन्देशं दत्तवान्। तस्य शीर्षकमस्ति युद्धे न बुद्धे एव भविष्यत्। मानवस्य भविष्यत् युद्धे नास्ति, बुद्धे एव अस्ति इति प्रधानमन्त्री श्री नरेंद्र मोदी महोदयः अवदत्। अस्मद्देशस्य विद्यमानस्य समुन्नतसांस्कृतिकपरम्परायाः कारणेन इमं विषयम् अन्ताराष्ट्रीयसमाजाय वक्तुं शक्नुमः इति। वर्तमानकालिकविश्वम् अस्मद्वचनानि शृणोति इति। न केवलम् अस्मद्वाणीम् अपि तु दक्षिणार्धगोलदेशानां वाणीमपि विश्वाय दृढतया प्रसारयन्तः स्मः इति नरेन्द्रमोदी महोदयः अकथयत्। भुवनेश्वरे 18तम प्रवासभारतीयदिनम् उपलक्ष्य आयोजिते सदसि द्वितीयदिने गुरुवासरे प्रधानमन्त्री भागं गृहीत्वा उदबोधयत्। सर्वं विश्वं खड्गैः साम्राज्यव्याप्तये निमग्नाः। तदानीम् अशोकचक्रवर्ती शान्तिमार्गम् अचिनोत्। तदेव भारतस्य वारसत्वबलम्। भारतदेशः इत्युक्ते लोकतन्त्रस्य माता। लोकतन्त्रः अस्माकं जीवनेषु अन्तर्भागः अस्ति। सः लोकतन्त्रः अस्माकं जीवनस्य शैली अस्ति। भिन्नत्वे एकत्वम् इति अस्माकं नियमः अस्ति। अतः वयं सर्वे युद्धे विश्वासं न कुर्मः। बुद्धौ एव अथवा बुद्धमहादेवे एव वयं विश्वासं कुर्मः। शान्तिमार्गम् अनुसरामः इति निवेद्य नमो नमः, धन्यवादाः, नमस्काराः।